नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 39तमं दिनम्। अस्तु, एकवारं गतकक्षायाः पाठमेकवारं दृष्ट्वा संक्षेपेण वयम् अग्रे सरामः। तत्र वयं श्चुत्व तथा ष्टुत्व प्रकरणं वयम् आरब्धवन्तः। तत्र पञ्चसूत्राणि सन्ति। तेषु वयं प्रथमं सूत्रं वयं समापितवन्तः। स्तोः शुणाश्चुः इत्येतत् सूत्रं। ततः परं लघुपरीक्षा तत्र लघुपरीक्षा अपि आसीत्। तां परीक्षाम् अपि समाप्य तत्र उत्तरम् अपि वयं परिशीलितवन्तः। इदानीम् एकवारं स्तोः शुणाश्चुः इत्यस्य सूत्रस्य लघु संक्षेपं दृष्ट्वा वयम् अग्रे सरामः। तत्र आहत्य पञ्चसूत्राणि सन्ति अस्मिन् प्रकरणे नाम अन्तःप्रकरणे। तत्र ष्टुत्वं तथा ष्टुत्वं च भवति। तत्र स्तोः शुणाश्चुः ष्टुनाष्टुः न पदान्ताठोरणां तोः षि शात् एवं पञ्चसूत्राणि सन्ति। तेषु ष्टुत्वविधायकं सूत्रं एकं स्तोः शुणाश्चुः, तस्य निषेधसूत्रम् अन्तिमं सूत्रं शात् इति। अनन्तरं ष्टुत्वविधानार्थं ष्टुनाष्टुः इत्येकं सूत्रं, तत्र निषेधार्थं द्वे सूत्रे न पदान्ताठोरणां तोः षि एवं पञ्चसूत्राणि सन्ति। तत्र प्रथमं सूत्रं दृष्टवन्तः। तत्र स्तोः शुणाश्चुः इत्यत्र यत्र यत्र स्तुवर्णः शुवर्णेन सह भवति तत्र स्तुवर्णस्य श्चुवर्णादेशः भवति इति दृष्टवन्तः। तत्र तृतीया अस्ति इति कारणेन तत्र श्चुवर्णः पूर्वनिमित्तमपि स्यात् अथवा परनिमित्तमपि स्यात्। अतः उभयता अपि तत्र स्तुवर्णस्य श्चु आदेशः भवति इति ज्ञातव्यम्। तत्र उदाहरणानि वयं दृष्टवन्तः। ततः पूर्वम् अत्र हल् सन्धिप्रकरणे कार्याणि क्रमशः भवन्ति इति दृष्टवन्तः। तत्र पदान्तजष्ट्वात् आरभ्य ततः परं ष्टुत्वं ष्टुत्वम् अनुनासिकसन्धिः, पुनः अपदान्तजष्ट्वं, ततः परं चर्त्वं पूर्वसवर्णः परसवर्णः, छत्वं लोपः, एवं तत्र कार्याणि क्रमशः भवन्ति इति ज्ञेयम्। क्वचित् तत्र क्रमः भिन्नः अपि भवति, परन्तु यत्र भवति तद्वयम् एकवारं स्मरामः। परन्तु सामान्यतया हल् सन्धि प्रक्रियायाम् अयमेव क्रमः सामान्यतया दृश्यते। यदि एतं क्रमं वयं सम्यक् जानीमः चेत् तर्हि तत्र सन्धिकार्यं सरलं भवति। अत्र भवद्भिः केनचित् पृष्टं वैयक्तिकरूपेण अत्र अयं क्रमः किमर्थं तत्र पूर्वतनस्तरे इत्युक्ते कोविदस्तरे तथा अन्येषु पूर्वतनस्तरेषु किमर्थम् अयं क्रमः न पाठ्यते इति। तत्र उत्तरं यदि एषः क्रमः आश्रयणीयः तर्हि तत्र अष्टाध्यायी ज्ञानम् अथवा व्याकरणशास्त्रज्ञानम् अपेक्ष्यते। अतः तत्र सः क्रमः न भवति पूर्वतनवर्गेषु। तत्र केवलं चर्त्वं ष्टुत्वं चष्टुम् इति वयं पठामः। तत्र क्रमः क्रमः अनिवार्यः इति नास्ति। तत्र कस्मिन्नपि क्रमे कार्यं कर्तुं शक्नुमः। परन्तु अत्र यदा वयं शास्त्रं पठामः अत्र वयं एतं क्रमम् आश्रयामः। सः एकः विषयः। तथा भवत्सु केचन शिक्षकाः अपि भवेयुः। प्रायशः भवन्तः इदानीम् अन्येभ्यः सन्धि पाठं पाठयेयुः। अतः कृपया तत्र एतं क्रमं एतत् क्रमानुसारं पाठः तत्र न आवश्यकः।
यदि क्रमानुसारं तत्र पाठः भवति चेत् तत्र प्राथमिकानां पाठने क्लिष्टता भवति। अतः वयं तत्र यथा पाठ्यक्रमे तत्र यथा अस्ति तथा वयं पाठयामः। परन्तु अयं क्रमः यदा वयं लघुसिद्धान्तकौमुदीतः यदा आरम्भं कुर्मः शास्त्रपठनं तदानीमेव अयं क्रमः भवति। अस्तु, इदानीं तत्र स्तोः श्चुनाश्चुः इत्यत्र कानिचन उदाहरणानि वयं दृष्टवन्तः। तत्र रामश्चेते, रामश्चिनोति, सच्चित्, अनन्तरं सार्गिञ्जयः इत्येवम् उदाहरणानि दृष्टानि। ततः परं पुनः तच्छेते, तच्छेते, तथा तच्चलति, तज्जगाम, तञ्ञकारः, तञ्ञकारः, एवं तत्र उदाहरणानि अस्माभिः दृष्टानि। पुनः मज्जति, अनन्तरं संशम्भु, म्लेच्छनीय, एवम् उदाहरणानि दृष्टानि। अस्तु, अत्र अग्रे स्तोः श्चुना इत्यत्र एकं स्मर्तव्यं, यत्र यत्र तकारः, थकारः, धकारः पदान्ते भवति अथवा तत्र प्रायशः जष्ट्वं तत्र भविष्यति अथवा अन्येन कार्येण तत्र स्तोः श्चुना श्चुः इत्यस्य प्रसङ्गः न्यास्यात्। अतः यदि तत्र जष्ट्वं झलां जशोन्ते इत्यनेन जष्ट्वं भवति, ततः परम् अत्र जश्वर्णाश्रितं श्चुत्वकार्यमेव अत्र भवति। अतः अत्र यद्यपि तत्र सत् एतत् दृष्टवन्तः खलु, अत्र सत् चित् इत्यत्र सत् इत्यत्र यद्यपि वर्गीयव्यञ्जनम् अस्ति, तत्र पदान्तजष्ट्वं तत्र भवति, तेन तकारस्य दकारादेशः भवति। ततः परं तत्र दकारस्य शुत्वं भवति। अतः कदापि तत्र प्रथमवर्गस्य वा द्वितीयवर्गस्य वा चतुर्थवर्गस्य वा तत्र प्रायशः साक्षात् पदान्ते शुत्वं न भवति। तत्र जष्ट्वं कृत्वा ततः परमेव शुत्वं भवति इति ज्ञेयं। परन्तु यत्र अपदान्ते प्रसङ्गः भवति, उदाहरणं संशम्भुः, अनन्तरं म्लेच्छनीयः इत्यत्र अपदान्ते शुत्वप्रसङ्गः भवति, तत्र कार्यं भवति। परन्तु जष्ट्वकार्यं यत्र यत्र पदान्ते दृश्यते तत्र सर्वत्र जष्ट्वं कृत्वा ततः परमेव शुत्वसन्धिः भवति, तत् ज्ञातव्यम्। तथा अत्र पश्यामः चेत् यत्र शुवर्णः पूर्वनिमित्तं भवति, अनन्तरं स्तुवर्णः तथा परं यत्र भवति, तत्र सर्वत्र अपि प्रायशः अस्य सूत्रस्य प्रसक्तिः नास्ति। अत्र पश्यामः चेत् याज्ञा, अनन्तरं यज्ञः इत्येवं यत्र अपदान्तस्थलमस्ति तत्रैव तत्र कार्यं भवति। परन्तु अन्यत्र सर्वत्र अपि तत्र कुत्वकार्यं तत्र भवति इति कारणेन तत्र अस्य सूत्रस्य प्रसङ्गः तत्र नास्ति। तथा अत्र शकारात् परं तवर्गीयवर्णः यत्र भवति तत्र शात् इति निषेधसूत्रेण तत्र श्चुत्वस्य निषेधः भवति। अतः अत्र किमपि अधिकं स्मर्तव्यं नास्ति। पूर्वतनचित्रे अत्र अस्याम् आवल्यामेव अस्माभिः उदाहरणानि अधिकानि स्मर्तव्यानि भवन्ति। अस्तु, इदानीम् अग्रे चरामः। अग्रिमं सूत्रं वर्तते ष्टुनाष्टुः इति एकं सूत्रम्। अत्र स्तोः श्चुनाश्चुः तद्वदेव एतत् सूत्रमपि भवति। ष्टुनाष्टुः इत्यत्रापि ष्टुना इति तृतीयाविभक्त्यन्तं, पुनः ष्टुः इति प्रथमाविभक्त्यन्तम्। अत्र स्तोः इति अनुवर्तते, अतः सकारस्य तथा तवर्गीयवर्णस्य इति अर्थः। पुनः ष्टुना शकारेण तथा टवर्गीयेन वर्णेन इति अर्थः। पुनः ष्टुः इत्यनेन शकारः टवर्गीयः इत्येवम् अर्थः गम्यते। कः अर्थः इति चेत् पूर्वतनसूत्रं यथा आसीत् तथैव अत्रापि स्तु वर्णस्थाने ष्टुवर्णः भवति। यत्र स्तुवर्णात् पूर्वं वा परं वा ष्टुवर्णः भवति, तत्र सर्वत्रापि ष्टुत्वं भवति इति अस्य सूत्रस्य अर्थः।
अत्र पूर्वनिमित्तं परनिमित्तमेव परिवर्तितं, परन्तु अन्यत् सर्वं कार्यमपि समानमेव अत्र भवति। अस्तु, इदानीं अत्रापि क्रमः अयमेव क्रमः। अत्र एकं स्मर्तव्यं, यद्यपि मया अत्र क्रमे श्चुत्वं ष्टुत्वम् इति पृथक् लिखितमस्ति, तथापि क्वचित् तत्र अपवादसूत्राणि भवन्ति। यतः तत्र श्चुत्वसूत्रं प्रथमं सूत्रं, तस्य अपवादसूत्रम् अस्य प्रकरणस्य अन्ते अस्ति। अतः यदि युगपत् तस्य कार्यं कर्तुं वयं प्रयत्नं कुर्मः, तथापि किञ्चित् यत्र निषेधसूत्रस्य प्रसक्तिः भवति तत्र किञ्चित् ज्ञातव्यम्। अस्तु, इदानीं ष्टुनाष्टुः इत्येतस्य उदाहरणानि वयं पश्यामः। तत्र रामस् षष्ठः इति उदाहरणं। तत्र रामस् इति रामः इत्यत्र विद्यमानस्य विसर्गस्य स्थाने सकारादेशः। तत्र शास्त्रे भिन्नरीत्या भवति, वयं विसर्गस्य स्थाने सकारः अस्ति इति चिन्तयामः। अतः रामस् षष्ठः इति आरम्भस्थितिः। तत्र जष्टुं न भवति, श्चुत्वं न भवति, अत्र ष्टुत्वं भवति। यथा तत्र सकारः स्तुवर्णः, षकारः ष्टुवर्णः, अतः उभयोः सङ्गे तत्र सकारस्य षकारादेशः, अतः रामश् षष्ठः एवं रूपं भवति। परन्तु ततः परम् अन्यानि कान्यपि कार्याणि तत्र न प्रवर्तन्ते। ततः परं तत्र तद्वदेव रामस् टीकते। अत्र उदाहरणं टवर्ग्यस्य उदाहरणं वर्तते। अत्रापि सा एव स्थितिः। अत्र रामश् टीकते इति अन्तिमं रूपम्। अत्र एकमेव सोपानम्, अत्र अधिकानि कार्याणि न सन्ति, तत् एकमेव सन्धिकार्यं तत्र भवति। परन्तु तत्र रामस्, तत्र रामप्रातिपदिकात् रामस् तद्रूपसिद्ध्यर्थं तत्र कानिचन सोपानानि भवन्ति, परन्तु तद् अस्माकं पाठ्यक्रमे न सन्ति। इदानीम् अग्रे तत् टीका इत्यत्र पुनः तद् इति दकारान्तं प्रातिपदिकम् अथवा दकारान्तं शब्दरूपम्। अत्र पदत्वात् तत्र जष्त्वं भवति, पुनः दकारस्य दकारादेशः भवति, तत् टीका। इदानीं तत्र स्तुवर्णात् परं ष्टुवर्णः वर्तते, अतः तत्र दकारस्य ष्टुत्वं भवति, तेन दकारादेशे कृते तत् टीका इति भवति। ततः परम् अत्र चर्त्वमपि भवति। अत्र खर्वर्णात् परे अस्ति इति कारणेन तत्र चर्त्वमपि अग्रे भवति, परन्तु तद् वयम् अग्रे पठिष्यामः। अत्र चर्त्वं भवन्तः जानन्ति, अतः अहम् अत्र लिखितवान्। अतः तत् टीका इति भवति, अन्तिमं रूपं तत् टीका इति रूपम्। अग्रे पुनः तद् डयते, अत्र डकारस्य उदाहरणम्। अत्र पुनः चष्टुं पदान्तचष्टुं भवति, पुनः दकारस्य ष्टुत्वे डकारादेशे कृते तत् डयते, तत् डयते इति रूपम्। अत्र चर्तुं न भवति, यतः तत्र खर्वर्णः नास्ति। अग्रे अत्र पेश् तृ इति तृच् प्रत्ययः। तत्रापि पेश् इत्यत्र जष्टुं न भवति, यतः तत्र पेश् इति तत्र पदान्तत्वं नास्ति। अत्र पेश् इति पदं नास्ति, अत्र पेश् इति किञ्चन धातुरूपम्, अतः तत्र जष्टुं न भवति। ततः परम् अत्र पेश् प्लस् तकारः वर्तते, अतः तकारस्य टकारादेशः भवति, अतः पेष्ट्रु इति रूपम्, पेष्ट्रु इति रूपम्। प्रथमाविभक्त्या तत्र पेष्ठा इति भवति, पेष्ठा, पेष्टारौ, पेष्टारः एवं रूपाणि भवन्ति। अत्र पदान्ते नास्ति, पदमध्ये तत्र सन्धिकार्यं भवति। अग्रे अग्रिमम् उदाहरणं पश्यामः। तत्र तत् नकारः, अत्र पुनः पदान्ते चष्टुवं भवति, ततः परं ष्टुत्वं भवति, तद् नकारः। यतः तत्र नकारः टवर्गीयः अस्ति, ष्टुत्ववर्णः, अतः तत्र ष्टुत्वं भवति। यत्र यत्र परवर्णः अनुनासिकवर्णः भवति, तत्र अनुनासिकसन्धिः अपि भवति इति वयं ज्ञातवन्तः।
अतः डकारस्य नकारादेशः भवति। सर्वदा अनुनासिकसन्धिः विकल्पेन एव भवति। अत्र अनुनासिकसन्धिः तथा चत्वमपि विकल्पेन एव भवतः। अतः तत्र तण् नकारः अत्र अनुनासिकसन्धिम् अकृत्वा पश्यामः चेत् तत्र तड् नकारः इति रूपम्, अनुनासिकसन्धौ तत्र तण् नकारः इति रूपद्वयं तत्र भवति। अत्र एतदपि वयं न पठितवन्तः, अनुनासिकसन्धिमपि वयम् अग्रे पठिष्यामः। अत्र अग्रिमम् उदाहरणं विद्वान् डयते। तत्रापि जष्ट्वकार्यं किमपि नास्ति, ततः साक्षात् ष्टुत्वकार्यं भवति। अत्र नकारात् परं डकारः, अतः क्षम्यतां, नकारात् परं डकारः, अतः नकारस्य नकारादेशः भवति, मूर्धन्यनकारः, अतः विद्वान् डयते इति रूपम्। अग्रिमम् उदाहरणं चक्रिन् ढौकसे इति उदाहरणं। गत्यर्थे ढौकसे इति प्रयोगः। अत्र चक्रिन् तत्र नकारात् परं ढकारः वर्तते, अतः नकारस्य ष्टुत्वे कृते नकारादेशे चक्रिन् ढौकसे इति रूपम्। अस्तु, इदानीम् अग्रे पश्यामः चेत् इदानीम् एतानि एव उदाहरणानि अस्माकं लघुसिद्धान्तकौमुद्यां सन्ति, तथा कानिचन अन्यानि उदाहरणानि अपि मया योजितानि। अत्र पश्यामः चेत् सकारात् परं यत्र ष्टुवर्णः भवति तत्र उदाहरणानि रामषष्ठः, रामष्टीकते, रामष्टकारः, एवम् उदाहरणानि। पुनः अत्रापि सकारात् परं यत्र मृदुव्यञ्जनं भवति, डकारः वा ढकारः वा नकारः वा, तत्र ऋत्वकार्यं भवति। यथा वयं तत्र ष्टुत्वसन्धौ अपि वयं दृष्टवन्तः। सकारात् परं यत्र डकारः धकारः नकारः यत्र भवति तत्र ऋत्वं कार्यं भवति, तद्वत् अत्रापि ऋत्वकार्यं भवति। पुनः नकारात् परं यत्र वर्गप्रथमः वा वर्गद्वितीयः वा भवति तत्र पुनः ऋत्वकार्यं भवति। वयम् अग्रे पठिष्यामः, सूत्राणि वयं पठिष्यामः। पुनः अत्रापि ष्टुत्ववत् वर्गप्रथमस्य, द्वितीयस्य, चतुर्थस्य च जष्टुवं भवति पदान्ते। अतः अपदान्ते उदाहरणानि न सन्ति, पदान्ते जष्टुवं भवति। अतः तत्र उदाहरणानि नैव लभ्यन्ते। जष्टुवे कृते ततः परं तत्र वर्गतृतीयस्य एव उदाहरणानि तत्र उपलभ्यन्ते। अतः तत्र उदाहरणानि टट्टीका, टट्टकारः, टड्डयते, टड्ढकारः, टड्नकारः, एवम् उदाहरणानि। पुनः नकारस्य उदाहरणानि विद्वान् डयते, विद्वान् ढकारः, विद्वान् नकारः, एवम् उदाहरणानि भवन्ति। अत्र ष्टुवर्णात् परं, इत्युक्ते ष्टु न तु वर्णात् परं यत्र षकारः भवति तत्र तोः षि इत्यनेन तत्र निषेधः भवति। अत्र अस्य ष्टुत्वम्, अनेन तत्र ष्टुत्वं न भवति, तत्र तोः षि इति एकं सूत्रं भवति, तेन तत्र निषेधः क्रियते। इदानीम् अपरत्र पश्यामः चेत् यत्र ष्टुवर्णः प्रथमः ततः परं ष्टुवर्णः यत्र भवति तत्र उदाहरणानि पश्यामः। तत्र यत्र षकारात् परं सकारः भवति, इदानीं यत्र षकारः पदान्ते भवति तत्र प्रायशः जष्टुवमेव भवति। अतः अत्र सर्वत्रापि षकारः यदि पदान्ते भवति तत्र सर्वत्र जष्टुवमेव भवति। परन्तु अत्र कानि उदाहरणानि सन्ति चेत् तत्र यत्र अपदान्ते कुत्रचित् षकारात् परं ष्टुवर्णः भवति चेत् तान्येव उदाहरणानि अत्र दत्तानि। अतः पिष्ट इत्यत्रापि पिष् प्लस् ताप्रत्यये कृते तत्र तकारः अस्ति, पुनः तकारस्य टकारादेशः भवति पिष्ट इति। पुनः द्विष्ट इति उदाहरणं, तत्र द्विष्ठ इति प्रत्ययः, अतः द्विष्ठ इति उदाहरणं। पुनः द्विष् ध्वं
इति स्थितौ पुनः तत्र षकारस्य डकारादेशः भवति, तेन द्विध्वम् इति रूपम्। यदि रूपाणि ज्ञातुम् इच्छन्ति तत्र द्विष् धातुम् एकवारं पश्यन्ति, द्विष् धातुं पश्यामश्चेत् तत्र एतानि लकाररूपाणि तत्र भवन्ति। अतः अत्र सर्वत्रापि पदान्तत्वं नास्ति, अतः तत्र कानिचन उदाहरणानि अपदान्तत्वे उपलभ्यन्ते, परन्तु पदान्ते तु सर्वत्र जष्टुमेव भवति। पदान्ते अत्रापि षकारात् परं यत्र तकारः भवति तत्रापि जष्टुमेव भवति। अस्तु, इदानीं तथा वयम् अत्र अन्ते आगच्छामश्चेत् तत्र डकारात् परं यत्र तकारः भवति तत्र उदाहरणं ईड् धातुः, तस्मात् लट्लकार प्रथमपुरुषे एकवचने ते इति आत्मनेपदी प्रत्ययः युज्यते। अतः ईड् ते इति स्थितौ तत्र ईटे इति रूपं भवति। वयं प्रायशः अग्रे पश्यामः कथं तत्र प्रक्रिया भवति, परन्तु सरला प्रक्रिया एव। ईटे इति रूपं तत्र ते इत्यस्य प्रथमं ष्टुत्वं भवति, तकारस्य टत्वं भवति, ततः परं डकारस्य टत्वं भवति। अतः तत्र ईटे इति रूपम्। अत्र प्रश्नः इस् letter on x-axis and y-axis has any meaning? अत्र तदेव, अत्र ये वर्णाः वामपार्श्वे सन्ति ते वर्णाः पूर्वनिमित्तवर्णाः। अतः षकारात् परं सकारः, षकारात् परं तकारः, षकारात् परं धकारः एवम् अवगन्तव्यम्। तद्वदेव पूर्वतन आवल्यां तत्रापि सकारात् परं षकारः, सकारात् परं टकारः। अत्र रामस् षष्ठः इति स्थितिः, रामस् षष्ठः, सकारः षकारः, अतः सकारात् परं षकारः अस्ति इति कारणेन अत्र तत् उदाहरणम् अत्र दत्तम्। अस्तु, इदानीम् अग्रे डकारस्य डकारे परे धकारः भवति, तत्र ऐठ्वम् इति रूपं। पुनः षट् प्लस् नवतिः षड्नवतिः इत्यपि रूपं भवति। अत्र एतद् उदाहरणं पुनः अग्रे वयं पश्यामः, षड्नवति इत्यस्य उदाहरणं, तथा ईटे इत्यस्यापि वयम् अग्रे पठिष्यामः। परन्तु अन्यत्र सर्वत्रापि न पदान्तात् ठोरणाम् इत्यनेन तत्र निषेधः भवति। अतः तत्र ष्टुत्वं न भवति, तत्र ष्टुत्वस्य निषेधः भवति। अतः एकं स्मर्तव्यं, यत्र ष्टुवर्णः परवर्णः भवति तत्र तोः क्षि इत्यनेन निषेधः। तद्वदेव यत्र टुवर्णः पूर्वनिमित्तं भवति तत्र न पदान्तात् ठोरणाम् इत्यनेन तत्र निषेधः। तदेव षड्नवतिः, तत्र वयम् अग्रे प्रक्रियां पश्यामः। एकनिमिषं निरीक्षां कुर्मः, अग्रे प्रक्रिया भविष्यति। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।